ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ श्रीमन्नारायणीयं सप्तत्रिंशत्तमं दशकं श्रीकृष्णावतार प्रसङ्गवर्णनम्। सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्घरे त्वत्कृता अपि कर्म शेषवशतो ये तेन याता गतिम् तेषां भूतलजन्मनान्दिति भुवां भारेण दूराधिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः। हा हा दुर्जन भूरि भारमथितां पार्थो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता महीं देवानावदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे। ऊचे चाम्बुजभूरमूनैः सुरा सत्यन्दरित्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरस्सरा वयमितो गत्वा पयो वारिधिम् नत्वा तं सुमहे जवादिति ययुः साकन्तवाकेतनम् ते मुग्धानिलसालिदुग्धजलधे स्थिरङ्गताः सङ्गताः यावत् त्वत्पदचिन्तनैकमनसस्तत्तावत् सपातो यावत् त्वत्पदचिन्तनैकमनसस्तावत् सपातोऽभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहौ वाक्यं तदा कर्ण्यताम् जाने दीनदशामहं जाने दीनदशामहं दिविशदां भूमेश भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवाथमिति त्वदीयवचनं पार्थो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावक कृपा पीयूष तृप्तात्मसु विख्याते मथुरापुरेऽखिल भवत् सान्निध्य पुण्योत्तरे धन्यान् देवगनन्दनामुदवहद्राजासु धन्यान् देवगनन्दनामुदवहद्राजाससूरात्मजः उद्वाहावसितौ तदीय सहज कंसोऽथ सम्मानयन् एतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्यास्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतान् तन्वीं कृपाणीमदात्
गृह्णानश्चिकुरेषु ताङ्खलमतिस्तौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यादो यातो गृहान् आद्यं त्वत्सगजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत् त्वन्मनसैव नारदमुनिः प्रोचेस भोजेश्वरम् यूयन्नन्वसुरासुराश्च यदवो जानासि किन्न प्रभो मायावी सहरिर्भवत्वदकृते भावी सुरप्रार्थनात् इत्याकर्ण्ययधून धूधुन ससौ सौरेश सूनूनहन् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधव रोहिणीं त्वमपि भो सच्चित्सुखैकात्मकः देवक्या जठरौ विवेशिथ विभो संस्तूयमानः सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे इति श्रीमन्नारायणीये श्रीमन्नारायणीये श्रीकृष्णावतार प्रसंग वर्णनं नाम सप्तत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टात्रिंशत्तमं दशकं श्रीकृष्णावतार वर्णनम्। आनंदरूप भगवन्नयितेवतारे प्राप्ते प्रदीप्त भवदङ्ग निरीयमानैः कान्तिव्रजैरिव घनाघनमण्डलैत्याम् आवृण्वती विरुरुचे किल वर्षवेला आसासु शीतलतरासु पयोदतोयैः आशासिताप्तिविवशेषु च सज्जनेषु नैषा करोदय विधौ निशि मध्यमायां क्लेशापहस्त्रिजगदां त्वमिहाविलासीः बाल्यस्पृशापि वपुषा दधुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभाषा शङ्खारिवारि जगदा परिभासितेन मेघासितेन परिलेशितसूतिगेः वक्षस्थली सुखनिलीन विलासी लक्ष्मी मंदाक्ष लक्षित कटाक्ष विमोक्ष भेदैः तन्मन्दिरस्य कलकं सकृतामलक्ष्मीं उन्मार्जयन्निव विरेजित वासुदेव सौरिस्तु धीरमुनिमण्डलचेतसोऽपि धूरस्थितौ वपुर्दीक्ष निजेक्षनाभ्याम् आनन्दबाष्पपुलगोद्गमगद्गदाद्रः तुष्टावदृष्टिमकरन्दरसम्भवन्तम् देव प्रसीद परपूरुषतापवल्ली निल्लु देव प्रसीद परपूरुषतापवल्ली निल्लूनदात्र समनेत्र कलाविलासिन् खेदानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादि तेन मुदितेन चिरन्नुतो भूः
मात्रा च नेत्रसलिला धृतगात्रवल्या स्तोत्रैरभिष्टुतगुणः करुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मातुर्गिरादधिधत्मानुषबालवेषम् त्वत् त्वत्प्रेरितस्तदनु नन्दतनूजया ते व्यत्यासमारचयितुं स हि सूरसूनुः त्वां हस्तयो त्वां हस्तयोरधृ त्वां हस्तयोरधृत त्वां हस्तयोरधृतचित्तविदार्य अम्भोरुहस्थकलहं सकिशोररम्यं जाता तदा पशुपद जाता तदा पशुपसद्मणियोगनिद्रा निद्रा विमुद्रितमथा कृतपौरलोकम् त्वत्प्रेरणात् किमिव चित्रमचेतनैर्यत् द्वारैः स्वयं व्यघटिसङ्घटितैः सुगाढम् शेषेण भूरि फनवारितवारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतः परस्पर त्वां धारयन् स खलु धन्यतमः प्रतस्थे सोऽयं त्वमीश मम नाश सोऽयं त्वमीश मम नाशय रोगवेगान् इति श्रीमन्नारायणीये श्रीकृष्णावतार वर्णनं नाम अष्टात्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयम् एकोनचत्वारिंशत्तमं दशकं योगमाया नयनादवर्णनम् भवन्तमयमुद्वहन् यदुकुलोत्वहो निस्तरन् तदर्श गगनोच्चलज्जलभराङ्कलिन्दात्मजाम् अहो सलिलसञ्जयश्च पुनरैन्द्रजालोदितः जरौघ इव तत्क्षणात् प्रपदमेयतामाययौ प्रसुप्तपशुपालिकान् निभृतमारुदत्पाभालिकाम् अपावृतकवाटिकां पशुपवाटिकामाविशन् भवन्तमयमर्पयन् प्रसवदल्पके तत्पदात् वगन् कपटकन्यकां स्वपुरमागतो वेगतः ततस्त्वदनुजारवक्षपितनिद्रवेगद्रवद्भटोत्तरनिवेदितप्रसववार्तयैवातिमान् विमुक्तचिकुरोत्करस्त्वरितमापतन् भोजराट् अतुष्ट इव दृष्टवान् भगिनिकाकरे कन्यकाम् ध्रुवं कपटशालिनो मधुहरस्य माया भवेत् असाविति किशोरिकां भगिनिका करालिङ्गिताम् द्विपो नलिनिकान्तराधिव मृणालिकामाक्षिपन् अयन् त्वदनुजामजामुपदपट्टगे पिष्टवान् अयन् त्वदनुजामजामुपदपट्टके विस्पिष्टवान् ततो भवदुपासको झटिति मृत्युपासादिव प्रमुच्य तरसैव सा समधिरूढरूपान्तरा अधस्तल अधस्तलमजग्मुषी विकशधस्तबाहुः महायुधमहो गता किल विहाय साधित्युते दृशं सतरकं सते किमु मया विनिष्पिष्टया बभूव भवदङ्कः क्वचन चिन्त्यतान्ते हितम् इति त्वदनुजा विभो खलमुदीर्य जग्मुषी मरुद्गणपनायिता भुवि च मन्दिराण्येयुषी प्रगे पुनरगात्मजा वचनमीरिता बुभूजा
प्रलम्भ भगपूतना प्रमुख दानवा मानिनः भवन्निधन काम्यया जगति बभ्रमुर्निर्भयाः कुमारक विमारकः किमिव दुष्करन् निष्कृपैः ततः पशुपमन्दिरे त्वयि मुकुन्द नन्द प्रिया प्रसूति शयनेशये रुदति किञ्चिदञ्चत्पदे विबुध्य विबुध्य वनिता जनैस्तनय संभवे घोषिते मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम् अहो खलु यशोदया नवकलाय चेतोहरम् भवन्तमलमन्तिके प्रथममापि मन्थ्यादृशा पुनः पुनः पुनस्तनभरन् निजं सपदि पाययन्ति या पुनस्तनभरन् निजं सपदि पाययन्त्यामुधा मनोहरतनुस्पृशा जगति पुण्यवन्तोऽधिकाः भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किन्नाददात् तथैव पशुपालकाः न मङ्गलन्ते निरे जगत्त्रितयमङ्गलत्वमिह पाहि मामामयात् इति श्रीमन्नारायणीये योगमाया नयनाद वर्णनं नाम एकोनचत्वारिंशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।